सर्वेभ्यो नमो नमः। ओम कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्राम् सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत् दुर्गां जयाख्यां त्रिदश परिवितां सेवितां सिद्धिकामयी त्रिदश परिवितां सेवितां सिद्धिकामयी। आभासि पटले समुपस्थितेभ्यः भवद्भ्यः सर्वेभ्यः आदौ प्रणम्य अद्य चैत्र शुक्ल प्रतिपदा अस्माकं भारतीयानां नूतनः वर्षः। अस्य वर्षस्य भवद्भ्यः सर्वेभ्यः भूयस्यः शुभकामनाः मङ्गलकामनाः। अत्र संस्कृतवाङ्मये नारीशक्तिविमर्शः इत्याख्यः कश्चित् विषयः यम् अभिलक्ष्य ऑनलाइन व्याख्यानमाला अद्य आरभ्य आयोज्यते। अवसरेऽस्मिन् अस्माकीना आर्षपरम्परा वर्तते यत् यस्य कस्यापि कार्यक्रमस्य आदौ मङ्गलाचरणं विधेयं, ततो कस्यचित् विशिष्टस्य विदुषः मुख्यविषयम् आदाय एकं विशिष्टवक्तव्यं बीजवक्तव्यं तावत् भवेत् इति धिया अद्य या एषा व्याख्यानमाला परिकल्पिता वर्तते तस्याः व्याख्यानमालायाः उद्घाटनसत्रम् उद्घाटनदिनम्। एतदर्थम् अस्माकं मध्ये संस्कृतजगतः विश्वविश्रुताः वरेण्य विद्वांसः आचार्याः वनमाली विश्वाल महोदयाः समुपस्थिताः सन्ति। आदरणीयानां वयं तावत् विशिष्टं व्याख्यानं प्राप्स्यामः, मार्गदर्शनं प्राप्स्यामः। तत्रादौ मङ्गलाचरणं प्रस्तोतुम् अस्माकं संयोजनसमितेः वरिष्ठाः मित्रमणयः मऊ जनपदस्य राजकीय महाविद्यालये संस्कृतविभागाध्यक्षाः डॉक्टर अवनीन्द्र कुमार पांडे महोदयाः वर्तन्ते। मङ्गलाचरणाय ते निवेद्यन्ते। धन धन्यवाद। सर्वमंगल मंगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते।
सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोस्तुते। मुखे ते ताम्बूलम् नयनयुगले कज्जलकला ललाटे काश्मीरम् विलसति गले मौक्तिकलता स्फुरत्काञ्ची शाटी पृथुकटितटे हाटकमयी भजामि त्वां गौरीं नगपति किशोरीमविरतम् भजामि त्वां गौरीं नगपति किशोरीमविरतम् भजामि त्वां गौरीं नगपति किशोरीमविरतम्। धन्यवाद चंद्रकांत महोदय। जी धन्यवादः। अतः परं भवतां सर्वेषाम् एकवारं पुनः पावनचरणेषु प्रणम्य परिचयपुरस्सरम् अस्याः व्याख्यानमालायाः उद्घाटनं व्याख्यानं मार्गदर्शनादिकं च प्राप्तुं वयं यतामहे प्रार्थयामहे। आदौ मित्राणि, किमर्थम् इयं व्याख्यानमाला अस्माभिः आयोजिता परिकल्पिता? मित्रमण्डलयः विद्वांसः परामर्शकाः तेषां मार्गदर्शनं प्राप्य अस्माभिः चिन्तितं सम्प्रति अस्माकं भारतीयानां नवीनोऽयं वर्षः अद्यारभ्य आरब्धः। तत्रापि छात्रकालादेव विशेषेण मम एकेन संस्थानेन सह सम्बद्धता जाता। तस्य नाम चातुर्वेद संस्कृत प्रचार संस्थानम्। अध्ययन काले एव केषाञ्चित् छात्राणाम् अध्येतॄणां समूहः एव अस्य संस्थानस्य स्थापनाम् अकरोत्। अद्य 25 वर्षाणि व्यतीतानि तस्य संस्थानस्य। तर्हि भारतीय परंपरायां 25 वर्षानन्तरं भवति तावत् रजत जयंती वर्षः। अतः रजत जयंतीम् अभिलक्ष्य एषा व्याख्यानमाला आदौ आरब्धा। अद्यारभ्य आवर्षं वयं यत्किमपि कार्यं सम्पादयिष्यामः। चातुर्वेद संस्कृत प्रचार संस्थानम् एकं शैक्षणिकं सांस्कृतिकं सामाजिकं संस्थानम् अस्ति। आदौ अस्य संस्थानस्य प्रथम अध्यक्षपदम् अलङ्कृतवन्तः भारत सर्वकारेण सम्मानिताः पद्मविभूषण सम्मानेन अलङ्कृताः पूज्याः वसिष्ठ त्रिपाठी गुरवः प्रोफेसर कमलेश झा महोदयाः, प्रोफेसर रामपूजन पांडे महोदयाः इति प्रभृतयः। आदौ एतेषां मार्गदर्शने अस्य कार्यम् आरब्धम्। ततः प्रथम कार्यकारिण्याः अध्यक्षत्वेन काशी हिंदू विश्वविद्यालयस्य तदानीन्तनाः व्याकरण विभागाध्यक्षाः पूज्याः प्रोफेसर रमेश चंद्र पंडा महोदयाः,
ते 10 वर्षाणि यावत् अस्माकं मार्गनिर्देशनं कृतवन्तः। ततः परं 15 वर्षेभ्यः अद्यावधि निरन्तरम् अस्माकं समेषां मार्गनिर्देशनं कुर्वन्तः सन्ति। सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य तुलनात्मक धर्मदर्शन विभागाध्यक्षाः आचार्याः प्रोफेसर हरिप्रसाद अधिकारी महोदयाः। मित्राणि, एषा आसीत् चातुर्वेद संस्कृत प्रचार संस्थानस्य तावत् काचित् लघु यात्रा, लघ्वी यात्रा। इदानीं न किमपि तावत् अधिकं समयं नीत्वा साक्षात् यदर्थं वयम् अत्र उपस्थिताः तेषां श्रद्धेयानां व्याख्यानं श्रोष्यामः। मित्राणि, जानन्ति भवन्तः प्रचारपत्रकमाध्यमेन यदद्य उद्घाटनभाषणाय अस्माकं मध्ये समुपस्थिताः सन्ति, केन्द्रीय संस्कृत विश्वविद्यालयस्य सम्प्रति देहली केन्द्रस्य डीन अकादमिक पदं विभूषयन्तः आचार्याः प्रोफेसर बनमाली बिस्वाल महोदयाः। एतेषां महोदयानां विषये किं ब्रवीमि। एकहोरा अपि कालः न्यूनः भविष्यति, तथापि समासे नैव किञ्चित् उक्त्वा प्रार्थयामि। महोदयाः मौलिक संस्कृत लेखकाः, कवयः, कथाकाराः, संपादकाः, समीक्षकाः, अनुवादकाः, शोध मार्ग निर्देशकाः, नैक शैक्षिक भूमिकासु कृतभूरि परिश्रमाः सुप्रतिष्ठिताः विद्वांसो वर्तन्ते। साहित्यिक सेवाम् अभिलक्ष्य उत्तर प्रदेश संस्कृत संस्थानेन बाणभट्ट बहुवारं विविध पुरस्कारादिभिश्च सम्मानिताः। पुनश्च दिल्ली संस्कृत अकादम्यापि पंडित राज जगन्नाथ, गिरधारी लाल गद्य रचना अखिल भारतीय गद्य रचना पुरस्कारः, अखिल भारतीय मौलिक रचना पुरस्कारः, हिंदी साहित्य सम्मेलन प्रयागराज द्वारा महामहोपाध्याय सम्मानः, एवमेव देशस्य विदेशस्य नैक संस्थाभिः 30 अधिक पुरस्काराः सम्मानाश्च महोदयाः विभूषिताः विविधैः सम्मानैः। इदानीम् एतेषां महोदयानां संस्कृतम्, आङ्ग्लम्, उत्कलम् एतासु 3 भाषासु अप्रतिहतगतयः वर्तन्ते। एते एतासु भाषासु कविकर्म निपुणाः, कथाकाराः, नाट्यकाराः वर्तन्ते। भारतवर्षस्य विविध क्षेत्रेषु एतेषां केन्द्रीय संस्कृत विश्वविद्यालयस्य विविध परिसरेषु सेवा जाता अस्ति, जायमाना वर्तते। एतेषां साहित्य यात्रायां काव्यतत्व समन्विति हस्तलेख शास्त्रम, भारतीय दर्शन कारिका प्रभृति शताधिक ग्रंथानां मणिमाला वर्तते। एतेषां 70+100 तावत् शोधकार्याणि शोधपत्राणि च प्रकाशितानि सन्ति। 70 पुस्तक समीक्षाः, 20 पुस्तकेषु पुरोवाक् आमुख भूमिका लेखनादिकं जातमस्ति। 200 राष्ट्रीय अंतरराष्ट्रीय शोध संगोष्ठीषु विभिन्नेषु पदेषु एते संलङ्कृताः सन्ति। एवमेव एतेषां निर्देशने 50 छात्राः शोधोपाधिं प्राप्तवन्तः सन्ति। एतेषां सर्जनात्मक कृतिषु 10 छात्राः शोधकार्यम् अपि कृतवन्तः। एतादृशं यद् महनीयं विशिष्टं च व्यक्तित्वं वर्तते
तदस्माकं पुरतः अस्ति इदानीम्। अतः तथा भूताः सम्मान्याः गुरुकल्पाः विश्व विश्वालमहोदयाः सादरं प्रार्थ्यन्ते। संस्कृतवाङ्मये नारीशक्तिविमर्शः इत्याख्यं विषयम् अस्माकं प्रस्तोतुं मान्याः आचार्य बनमाली विश्वालमहोदयाः। प्रणामः गुरुः। नमः सर्वेभ्यः। ध्वनिः श्रूयते सम्यक्? आम्। नारीशक्तिं मुदा वन्दे दैवीं तथा च मानवीं जगदीदं जया शक्त्या शक्तिमदस्ति सर्वथा। नमोऽस्तु नवदुर्गाभ्यः चैत्रेऽस्मिन् नवरात्रके नवदेव्यः प्रकुर्वन्तु नववर्षे च मङ्गलम्। सिद्ध्यतु नववर्षोऽयं नारीशक्तिविवर्धकः। नारीशक्तिव राष्ट्रस्य प्रगतिः सर्वपक्षतः। चर्चास्ति नारीशक्तेश्च पूर्णे संस्कृतवाङ्मये चर्चा वैदिकसाहित्ये पौराणिके च लौकिके। चर्चा रामायणेऽप्यस्ति जानक्याश्च प्रसङ्गतः द्रौपद्याश्च प्रसङ्गेऽपि महाभारतपर्वसु। कालिदासीय साहित्ये काव्यान्तरेषु केषुचित् तथ्यानि चोपलभ्यन्ते नारीशक्ति प्रसङ्गतः। अस्मिन् भारतीय नवसंवत्सरावसरे पवित्रस्य चैत्रनवरात्रस्य प्रथमे दिवसे संस्कृतवाङ्मये नारीशक्तिविमर्शः इति विषयम् अधिकृत्य स्वकीय रजतजयन्तिवर्षमभिलक्ष्य काशीस्थेन चातुर्वेद संस्कृत प्रचार संस्थानेन समायोजितायाः वर्चुअल व्याख्यानमालायाः आभासीय व्याख्यानमालायाः उद्घाटन सत्रे तत्र भवतां समेषां हार्दिकं स्वागतम् अभिनन्दनं च करोमि। एतदवसरे आयोजकांश्च धन्यतावचांसि वितरामि। यथा मान्याः राष्ट्रीयाध्यक्षाः आचार्याः हरिप्रसाद अधिकारिणः, संयोजकाः डॉक्टर चंद्रकांत दत्त शुक्ल महोदयाः, सर्वे च आमन्त्रिताः वक्तारः ये च मम पूर्वपरिचिताः सन्ति। नारीशक्तेः प्रतिनिधिस्वरूपाः वक्तृभूमिकासु श्रोतृभूमिकासु च समुपस्थिताः विदुष्यः। वयं सम्पूर्णस्य संस्कृतसाहित्यस्य अवेक्षणम्, आकलनं, मूल्यांकनं च कुर्मश्चेत् तर्हि सर्वत्र स्त्रीणां गौरवपूर्णं स्वरूपं द्रष्टुं शक्यते। विशिष्य वैदिकसाहित्ये संहितासु, ब्राह्मणग्रन्थेषु, आरण्यग्रन्थेषु, महनीये च उपनिषत् साहित्ये, पारंपरिके पौराणिके साहित्ये, पुराणेषु उपपुराणेषु, लोकप्रिय लौकिके साहित्ये प्राचीने तथा आधुनिके, तथा काव्य, महाकाव्य, कथा, उपन्यास, नाट्य आदिषु गौरवमयी नारी प्रशस्तिः तथा नारीशक्ति प्रशंसा च दरीदृश्यते। एवं वस्तुतः संपूर्णे संस्कृतवाङ्मये नारीणां किमपि प्रतिष्ठितं स्वरूपं दृग्गोचरी भवति, येन नारी प्रशस्तिः गौरवान्विता वर्तते। ऋग्वैदिककालिके भारते नारीणां कृते विशेषाधिकारः प्राप्तः आसीत्। ऋग्वेदे पतिप्रियया पत्न्या ईश्वरस्य तुलना कृता वर्तते। अतः संहितासु स्त्री एव गृहमिति उच्यते, यथा अनाबाद्य पतिजुष्टेव नारी इत्यादि ऋग्वेदे। न केवलं वेदाध्ययने अपितु यज्ञे अपि नारी ब्रह्मापदम् अलङ्करोति इति प्रमाणं ऋग्वेदे समुपलभ्यते। ऋग्वैदिक भारते स्त्रीणां गृहे
विशेषाधिकाराः आसन्। अतः संहितासु स्त्री गृहेति उच्यते। अथर्ववेद मतानुसारं परिवारे एव न, किन्तु समाजे नारी साम्राज्ञी पदस्य अधिकारिणी भवति। समाजे परिवारे च नारी साम्राज्ञी पदम् अधिगच्छति इति वर्णनं तत्र द्रष्टुं शक्यते। साम्राज्ञी श्वशुरे भव, साम्राज्ञी श्वश्रुवां भव, ननन्दरी साम्राज्ञी भव, साम्राज्ञी अधिदेवृषु इत्यादि वचनं तत्र उपलभ्यते। तत्रैव उच्यते यत् समेषु याज्ञिककार्येषु पत्न्याः उपस्थितिः आवश्यकी वर्तते। अजज्ञो वै वा एषा यो अपत्निकः एवं वचनं तत्र अस्ति। अथर्ववेदे स्त्रीणां शूरता विषये चर्चा वर्तते। स्त्रियः अजेयाः अदृश्याश्च आसन् इति तत्र कथ्यते। यथा इन्द्राण्याः स्वरूपं तत्र एवं वर्णितमस्ति। इन्द्राण्ये तु प्रथमा अजिता अमुषिता पुरः इति। अथर्ववेदे स्त्रीणां पुनर्विवाहस्य विधवा विवाहस्यापि चर्चा दृश्यते। पुनर्विवाहिता स्त्री पुनर्भूरिति कथ्यते। समालोको भवति पुनर्भुवपिरः पतिः एवं तत्र वचनं वर्तते। ब्राह्मणग्रन्थेषु यथा शतपथब्राह्मणे पतिः स्त्रीणां प्रतिष्ठारूपेण वर्णितः। पत्यो ह्येव स्त्रियै प्रतिष्ठा एवं। धर्मसूत्रेषु अपि वशिष्ठ धर्मसूत्रे माता उपाध्यायात् आचार्यात् पितुश्च श्रेष्ठा भवति इति कथ्यते। उपाध्यायात् दशाचार्यः, आचार्याणां शतं पिता, पितुर्दशशतं माता गौरवेण अतिरिच्यते। स्मृतिग्रन्थेषु विशिष्य मनुस्मृतौ कथ्यते यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः। अयं च समुद्घोषः नारी विमर्श प्रसंगे, नारी शक्ति विमर्श प्रसंगे संपूर्णं विश्वं चमत्करोति। मनुः एवमपि मनुते यत् यस्मिन् गृहे दंपती परस्परं सन्तुष्टो भवतः तत्र कल्याणं ध्रुवम् अस्ति। सन्तुष्टो भार्यया भर्ता, भर्त्रा भार्या तथैव च, यस्मिन्नेव कुले नित्यं कल्याणं तत्र वै ध्रुवम्। गृहे स्त्रीणाम् उपस्थितिरेव सुखदा वर्तते इति प्रायः संस्कृतवाङ्मये वर्णनं लभ्यते। तद्यथा मनुना प्रोक्तं भोजनसमये स्त्रीणां दर्शनमात्रेण खाद्यस्य स्वादु द्विगुणितं भवति, तथा तासां परिवेषणेन च स्वादु चतुर्गुणं जायते। सहभोजनेन स्वादु अष्टगुणमिति मन्यते। दर्शने द्विगुणं स्वादु, परिवेशे चतुर्गुणं, सहभोजे चाष्टगुणम् इत्येतन् मनुरब्रवीत्। उपनिषत् साहित्ये तैत्तिरीय उपनिषदि पितृदेवो भव इत्यतः पूर्वं मातृदेवो भव इति कथ्यते। एतेन नारी प्राधान्यम् अवगम्यते। भगवतः सर्वव्यापकतां व्यक्तीकर्तुं श्वेताश्वतर उपनिषदि ईश्वरः सर्वप्राणिषु सक्रियः वर्तते इति वर्णनं तत्र वर्तते। तत्र च सर्वप्रथमं स्त्रीणां नामरूपाणि स्मर्यन्ते। त्वं स्त्री, त्वं पुमानसि, त्वं कुमार उत वा कुमारी, त्वं जीर्णोदण्डेन वञ्चसि एवं तत्र वर्तते। उपनिषत्सु विदुषीणां नारीणां चर्चा वरिवर्तते। बृहदारण्यकोपनिषदि विदुषी गार्गी याज्ञवल्क्याय ब्रह्म विषयकं प्रश्नं करोति। याज्ञवल्क्यस्य पत्नी मैत्रेयी अपि उत्तमा विदुषी आसीत्, या मुक्ति विषयके ज्ञाने रुचिमती दृश्यते। ऋग्वेदस्य केषुचित् सूक्तेषु ऋषिकाणां वर्णनं लभ्यते। ऋग्वेदस्य मन्त्राः नोच्यन्ते, केवलं नामानि मया उच्चार्यन्ते।
कक्ष्यावती, घोषा, लोपामुद्रा, अपाला, सूर्या, इंद्राणी, शची, सर्पराज्ञी, विश्ववरा च। एवमेव बृहदारण्यकोपनिषदि ऋषिकाणां नामानि इत्थमुल्लिख्यन्ते। घोषा, गोधा, विश्ववारा, अपातो, निश्चनिषत्, ब्रह्मजाया, जुहुर्नाम, अगस्त्यस्य सुषादितिः, इंद्राणी, चंद्रमाता च, शर्मा एवं श्रीर्लाख्या, सर्पराज्ञी वाक्, श्रद्धा, मेधा च दक्षिणा, रात्रि, सूर्या च सावित्री, वादिन्य ईरिताः। एतेन नारीणां शिक्षाग्रहणे शिक्षाप्रदाने च पूर्णाधिकारः आसीदिति सिद्ध्यति। पुराणेषु 16 प्रकाराणां मातॄणां वर्णनं लभ्यते। स्तनदात्री, गर्भदात्री, भक्ष्यदात्री, गुरुप्रिया, अभीष्टदेवपत्नी च, पितुः पत्नी च कन्यका, सगर्भकन्या, कन्या भगिनी, पुत्रपत्नी, प्रिया प्रसुः, मातुर्माता, पितुर्माता, सोदरस्य प्रिया तथा, मातुः पितुश्च भगिनी, मातुलानि तथैव च, जनानां भेदविहिताः मातरः 16 स्मृताः। एवं ब्रह्मवैवर्त पुराणे ऐसा उल्लेखः वर्तते। पुराणेषु विशिष्य महाभारते तथा महाभारतस्य शान्तिपर्वणि तथा ब्रह्मवैवर्तपुराणे नारीं विना, नारीमित्युक्ते मातरं विना, गृहिणीं विना गृहम् अरण्यवत् भवति इति वर्णनं तत्र लभ्यते। यस्य माता गृहे नास्ति, गृहिणी वा सुशोभिता, अरण्यं तेन गन्तव्यं, यथारण्यं तथा गृहम् इति वचनं तत्र अस्ति। भार्यायाः उपेक्षा क्रियते चेत् तस्याः अभिशापाच्च नरकवासो भवति इति वर्णनमपि लभ्यते ब्रह्मवैवर्तपुराणे। अनपत्यां च युवतीं कुलजां च पतिव्रतां त्यक्त्वा भवेद् सन्न्यासी ब्रह्मचारीयति इति वा, वाणिज्ये वा प्रवासे वा चिरं दूरं प्रयाति जः, तीर्थे वा तापसे वापि मोक्षार्थं जन्म खण्डितं, न मोक्षस्तस्य भवति धर्मस्य स्खलनं ध्रुवम्, अभिशापेन भार्यायाः नरकं च परत्र च। यह प्राधान्यर्थं राधायाः नाम आदौ उच्चार्यते। आदौ राधां समुच्चार्य पश्चात् कृष्णं विदुर्बुधाः। एवं अन्यानि पद्यानि सन्ति। राधा कृष्णेति गौरी, गौरीशेत्येवं शब्दः श्रुतौ श्रुतः। वाल्मीकि रामायणे सामाजिक मर्यादा कारणात् मर्यादा पुरुषोत्तमेन प्रजानुरञ्जनेन भगवता श्रीरामेण देव्याः सीतायाः परित्यागोऽपि कृतः। तत्रैव गृहिणी गृहमुच्यते इति प्रतिपादयता व्यासेन शान्तिपर्वणि गृहस्य परिभाषा व्याजेन समाजे परिवारे च स्त्रियः महत्वपूर्णा भूमिका रेखाङ्किता। गृहं तु गृहिणीहीनम् अरण्यसदृशं मतं, गृहिणी गृहमुच्यते इति शान्तिपर्वणि अपि वर्तते। एवमेव महाभारते सत्तामदेन कौरवैः द्रौपद्याः चिरहरणमपि प्रसङ्गेऽस्मिन् उल्लेखनीयं। महाभारतस्य द्रौपदी अपि तत्र नारीशक्तेः प्रतीकभूता वर्तते। कथाः भवन्तः जानन्ति द्रौपद्याः विषये, केन रूपेण सा समाजस्य उपेक्षां, समाजस्य अवहेलनां, समाजस्य अवमाननं च सोढ्वा कथम् आत्मानं प्रतिष्ठितवती इति भवन्तः जानन्ति। तत्रैव शान्तिपर्वणि उच्यते नास्ति मातृसमं त्राणं नास्ति मातृसमा प्रिया। मातृसमं त्राणं नास्ति, मातृवत् न कोऽपि अन्यः वर्तते यः त्राणं कर्तुं रक्षितुं शक्नोति। तत्र एवमपि उक्तं वर्तते यत् माता पितुरपि श्रेष्ठः गुरुः मन्यते, नास्ति मातृसमाच्छाया, नास्ति मातृसमागतिः, नास्ति मातृसमो गुरुः इति महाभारते शान्तिपर्वणि। तत्रैव पति पत्नी पत्युः सर्वोत्कृष्टः बन्धुः वर्तते इति तत्र
प्रमाणं लभ्यते। नास्ति भार्या समो वन्दे, नास्ति भार्या समागतिः, नास्ति भार्या समो लोके सहायो धर्म संग्रहे। एवं नारी विमर्श संदर्भे न केवलं पुराणेषु रामायण महाभारतादिषु किन्तु लौकिक साहित्येपि नैकानि उदात्तानि उदाहरणानि द्रष्टुं शक्यन्ते। यथा कालिदासस्यापि विचारधारा अत्यन्तं प्रगतिशीला दृश्यते। तस्याः कालिदासस्य नारी बाला, षोडशी, पत्नी, माता, आराध्या तथा विश्व कल्याणकारिणी च वर्तते। कालिदासस्य नायिका मनसा वाचा कर्मणा पत्यै प्रियतमाय च समर्पिताः सन्ति। तेन कालिदासेन एकस्याएव गृहिण्याः नानारूपाणि उद्भावयता। क्वचित् गृहिणी सचिवः सखीमिथः प्रियशिष्या ललिता कलाविधौ यथा रघुवंशे। एवमेव रघुवंशे अन्यत्र सीता एतदेव उक्त्वा धरित्र्यां समाहिता भवति। वाङ्मनः कर्मभिः पत्युः व्यभिचारो यथा न मे, तथा विश्वम्भरे देवी मामन्तर्धातुमर्हसि। तथैव अभिज्ञानशाकुन्तले शकुन्तला अपि दुष्यन्तेन लाञ्छिता सती कथयति, भगवती वसुधे देहि मे विवरम्। तो यदा नारी विमर्शः अस्माभिः क्रियते, केवलं नारी शक्तेः प्रसङ्गाः न भवन्ति। नारीणाम् उपेक्षा यत्र अभवत्, नारीभिः यत्र अन्यायः अभवत्, तद्विषयेपि प्रसङ्गतः क्वचित् चर्चा आयास्यत्येव। रघुवंशस्य अजः इन्दुमतीं गृहिणी सचिव सखीमितः यथा मया पूर्वम् उक्तम् एवं संबोधयति। तत्रैव अभिज्ञानशाकुन्तले क्वचित् स्त्रीणाम् अशिक्षितपटुत्वम् इति वचनेन नारीशक्तिः उद्भाविता वर्तते। प्रत्युत्पन्नमतिः स्त्रीणाम् इत्यपि वचनम् अभिज्ञानशाकुन्तले लभ्यते। क्वचिच्च मालविकाग्निमित्रे निसर्गनिपुणाः स्त्रियः इति वचनम्। एतैः वचनैः वस्तुतः नारी वर्गस्य प्रशस्तिगानं कृतं वर्तते कविभिः। एतेन कालिदासस्य नारीदृष्टिः स्पष्टं संकेतिता वर्तते। भवभूतिः अपि जायायाम् एव कश्चित् उदात्तान् भावान् अनुभूय वदति, इयं गेहे लक्ष्मीः, इयम् अमृतवर्तेर्नयनयोः, अस्याः वश्याः स्पर्शे वपुषि बहुलश्चन्दनरसः। एवमेव सूफी कवीनाम् उमर खय्यमादीनां साकी इत्याख्या प्रियतमा ईश्वररूपा वर्तते इत्यपि वक्तुं शक्यते। एतत् चिन्तनानुसारं नारी काचित् क्वचित् भोगसाम्यरूपेण वर्णिता, क्वचित् ततः भिन्नं किमपि उदात्तं स्वरूपं नारीणां वर्णितमस्ति। एवमेव उत्थान विकासाभ्यां सह पतनं तथा शोषणं न केवलं भारतीय संस्कृतौ किन्तु वैश्विक संस्कृतौ द्रष्टुं शक्यते। परन्तु एतां सामाजिकीं दुस्थितिं दूरीकर्तुं समये समये सामाजिक सांस्कृतिक धार्मिक राजनैतिकादि विभिन्न स्तरेषु आन्दोलनमपि जातं। क्वचित् स्वयं नारीभिः आन्दोलनं कृतं, क्वचित् नारीणां कृते अन्यैश्च पुरुषैः आन्दोलनं कृतं। विभिन्न भाषाभाषिषु साहित्यकारेष्वपि नारीदशां प्रति जागरूकता दृश्यते। तत्र
वैचारिकी क्रान्तिरपि द्रष्टुं शक्यते। आधुनिक संस्कृत साहित्येपि स्वातंत्र्य पूर्व साहित्यात् स्वातंत्र्योत्तर साहित्यस्य यः मुख्यः भेदः दृग्गोचरी भवति तदस्ति पुरातन मूल्यानां विरोधे प्रतिक्रिया तथा नवीन मूल्यानां स्थापनं च। आधुनिक संस्कृत साहित्येपि नारीणां स्थानं न्यूनं न अंकितम्। यतो हि साम्प्रतिके समाजे नारीणां जीवनशैल्यां प्रभूतं परिवर्तनम् आगतम्, अतएव साहित्येपि परिवर्तनं स्वाभाविकमेव। परिवर्तनं प्रकृत्याः नियमः अस्ति। तत्प्रभावात् साहित्यं साहित्यकारो वा कथम् अस्पृष्टो भवेत्। प्राचीन संस्कृत साहित्ये सर्वत्र नारीणाम् आदर्शात्मिकाः प्रवृत्तिः दृश्यते, किन्तु आधुनिक संस्कृत साहित्ये कविः आदर्शस्य संस्थापनं द्वन्द्वात्मके परिप्रेक्ष्ये करोति। समकालिक साहित्ये नारीणां विभिन्न समस्याः यथा सामाजिक भेदभावः, यौन उत्पीडनं, यौन हिंसा, गृहहिंसा, लैंगिकी असमानता इत्याद्युपरि बलं दीयते। तदधिकृत्य काव्यानि लिख्यन्ते। अद्यतनीया नारी पुरुषाणामिव शिक्षिता सुसंस्कृता च वर्तते। जीवनवृत्ते सचेष्टा सा कुत्रापि गन्तुम् आगन्तुं च स्वतन्त्रा अस्ति। काव्येपि तत् परिवर्तित स्वरूपस्य चित्रणम् आवश्यकम्। तच्च परिवर्तितं स्वरूपं पक्षे यत्र पुरातन परम्पराभिः पूर्णरूपेण बन्धुं न शक्यते, तथैव अपरतः तत् सर्वथा बन्धनरहितमपि कर्तुं न शक्यते। आधुनिक संस्कृत साहित्ये एतादृशं किञ्चित् स्वरूपं नारी विमर्श स्वरूपं दृश्यते। सिमोन आधुनिक नारीवादस्य प्रतिष्ठाता मन्यते। एवं यदि फेमिनिज्म विषये पाश्चात्यैः या चर्चा क्रियते तत्र सिमोन आधुनिक नारीवादस्य प्रतिष्ठाता इति मन्यते। दि सेकेंड सेक्स इत्यनेन स्वपुस्तकमाध्यमेन सिमोनः संपूर्णाय विश्वाय नारी सशक्तिकरणात्मकः सन्देशः प्रदत्तः। परन्तु वस्तुस्थितिस्तु एवं वर्तते यत् 400 वर्षेभ्यः पूर्वं भारते मीराबाई इत्यनया स्त्रीरूपेण पृथक् अस्तित्वं तथा स्वतन्त्रा सत्ता च समुद्घोषिता। राजगृहस्य वधूः भगवत्प्रेम्णा उन्मत्तेव मार्गेषु अटन्ति, मन्दिरेषु एकाकिनी गच्छन्ति, आयान्ति, भजनं कीर्तनं च कुर्वन्ति तथा नृत्यन्ति गायन्ति च परिभ्रमणं कृतवती इति वर्णनम् अस्माभिः दृष्टम्। ज्ञानोपरि तु सर्वेषाम् अधिकारः अस्ति। सम्भवतः मीराबाई समयात् पूर्वमेव स्त्री स्वतन्त्रता विषये जागरूका आसीत्। तद्विषये तया एका क्रान्तिः रचिता। अतएव मीराबाई बाबरी इति संज्ञां लब्धवती। परन्तु सन्तोषस्य महानयं विषयः यत् सा न कदापि पराजयं स्वीकृतवती। एवमेव वयं जानीमः अरुन्धत्याः विषये। न कमपि रुन्धति इति अरुन्धत्याः व्युत्पत्तिः भवति। पुराणेषु जनश्रुतिषु
अरुन्धती विविध स्वरूपेषु वर्णिता वर्तते। क्वचित् वसिष्ठपत्नी, क्वचित् धर्मस्य पत्नी, दक्षस्य कन्या, अरुन्धती नाम्नी प्रभाति तारा। अरुन्धती नाम व्रतविशेषः अपि तत्र वर्तते। औषधी, अरुन्धती नाम्नी औषधी अपि वर्तते। वैधव्यात् मुक्तये संतान प्राप्तये च स्त्रीभिः अरुन्धती व्रतः पाल्यते, परिपाल्यते। एषः व्रतः वसन्त ऋतोः प्रारम्भे तृतीयदिवसादारभ्य त्रिरात्रं यावत् प्रवर्तते। किमर्थम् अहं वदामि, तत्र अरुन्धती द्वयी तत्र प्रधानतां भजति, वसिष्ठपत्नी अरुन्धती तथा तारा अरुन्धती। संस्कृतसाहित्ये वर्णितम् अरुन्धत्याः चरित्रम् उपेक्षितम् अवहेलितं च प्रतीयते। अत एव आधुनिककविभिः इदानीम् अरुन्धतीम् अधिकृत्य काव्यानि लिखन्ति। स्त्रीस्वतन्त्रतायां महादेवी वर्मा महोदयायाः यत् योगदानं वर्तते, तस्याः कृते आधुनिकी मीरा तथा अथवा भारतीय सिमोन इति अभिधानम् उचितं मन्यते। महादेवी वर्मा महोदयायाः मतमिदं वर्तते यत् विवाहे कस्याश्चित् व्यक्तेः साहचर्याय इच्छा प्रधाना भवेत् स्त्रीणां विवाहे, न तु आर्थिक समस्याजन्या विवशता। विवाहः नारीणां विवशता न भवेत्। ताः यदा इच्छन्ति पुरुषस्य साहचर्यं ताभिः यदा यदा इष्यते तदैव ताभिः विवाहः क्रियते। स्त्री विकासस्य चरमसीमा तस्याः मातृत्वे भवितुम् अर्हति। अहं केवलं महादेवी वर्मा महोदयाः कथनम् अनुवदामि, परन्तु एतत् कर्तव्यं सा स्वमानसिक शारीरिक शक्तिं प्रतोल्य स्वेच्छया स्वीकुर्यात्, न तु परवशीभूता सति। तासाम् एतत् मन्तव्यं, महादेवी वर्मा महोदयानाम् एतत् मन्तव्यं वर्तते यत् स्त्रियः विवाहबन्धे अथवा मातृत्वसम्बन्धे निर्णयं ग्रहीतुं तदैव स्वतन्त्रा भविष्यन्ति यावत् ताः स्वावलम्बिन्यो भविष्यन्ति। अत एव इदानीं नार्यः प्रायः स्वावलम्बिन्यः भवन्ति, तस्य आवश्यकता अपि वर्तते। संक्षिप्य वदामश्चेत् महादेवी वर्मा महोदयायाः स्त्रीस्वतन्त्रतायाः अर्थः वर्तते स्त्रीपुरुषयोः सामाजिकजीवने सामञ्जस्यं। सा प्रतिहिंसायाः वार्तां न करोति। शृङ्खलां त्रोटयितुं यदि कथयति तर्हि बन्धनमुक्त्योः सीम्नां चर्चामपि करोति। एवं नारीशक्तिविषये संस्कृतवाङ्मये सर्वत्र वर्णनम् उपलभ्यते। आधुनिक संस्कृतवाङ्मये कीदृशं स्वरूपम् अस्ति इति मयापि बहुवारम् अन्यत्र चर्चितम्। अत्र अस्मिन्नेव विषये अन्यानि व्याख्यानानि सन्ति। मन्ये श्वः तत्र मंजुलता शर्मा महोदयाः व्याख्यानं तत्र वर्तते। अत एव पुनः पृष्ठपेषणं भविष्यति, पुनरुक्तिश्च भविष्यति इति मन्यमानः। अहम् आधुनिकसंस्कृतसाहित्यस्य उदाहरणानि न प्रयच्छामि, केवलं संकेतमात्रेण मया अत्र चर्चा विहिता। एवमपि वैदिकसाहित्ये
उपनिषत् साहित्ये पौराणिक साहित्ये नारीशक्ति विमर्शः कथं वर्तते इति अन्येपि वक्तारः स्वपद्धति वदिष्यन्ति। अत्र अत्र उद्घाटनभाषणं वर्तते। अत्र विस्तारशः चर्चा न भवेत्, सङ्केतरूपेण किञ्चित् चर्चनीयम् आसीत्। मया तदेव दायित्वं निर्व्यूढम्। अतः अन्ते सर्वांश्च आयोजकान्, अत्र मां ये आमन्त्रितवन्तः, मां स्मृतवन्तः, तेभ्यः सर्वेभ्यः स्वकीयं कार्तज्ञवचांसि विनिवेद्य विरमामि विस्तरात्। धन्यवादाः। बहुत बहुत धन्यवाद आचार्यवर। वस्तुतः बीज वक्तव्य किसे कहा जाता है, यह आज देखने को मिला। बहुधा सुनते हैं हम लोग, लेकिन किसी एक ही पक्ष को लेकर पूरी बात हो जाती है, कहीं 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 अति विस्तार हो जाता है किसी एक पक्ष का। लेकिन समग्र विषय का सिंहावलोकन ये प्रायः देखने को मिलता है, जो यह एक आज हम सबको आप द्वारा प्राप्त हुआ है। वैदिक काल से लेकर के आधुनिक कवियों की जो दृष्टि है, उस दृष्टि में नारी की स्थिति का आपने सम्यक दिग्दर्शन कराया हमें। यद्यपि प्राचीन साहित्य, प्राचीन वाङ्मय, यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः, यत्रैताः न पूज्यन्ते सर्वास्तत्र फलाक्रियाः, प्रायः इसको लोगों ने सम्मान किया है। और आधुनिक साहित्य में आपने जैसा कि कहा, चूंकि आज की नारी सशक्त है, सुशिक्षित है और पुरुष की तरह सर्वत्र उपस्थित है, उसकी सत्ता है, उसकी शक्ति है। तो आज का जो लेखक है वह द्वंद्वात्मक भाव में जीता हुआ, या द्वंद्वात्मक भाव में दोनों ही पक्षों को अपने काव्यों में, अपनी रचनाओं में स्थान देता है। आप एक स्वयं आधुनिक कवियों में सिरमौर हैं, वरेण्य आचार्य हैं। शताब्दी ग्रंथों की माला आपके यश का गान करती है, आपकी यशस्विता को का पहचान कराती है। तो ऐसे वरेण्य आचार्य को पा करके हम सब कृतकृत्य हैं। इसकी रूपरेखा बना रहे थे तो सोचे कि आरंभिक व्याख्यान किनका कराया जाए। कई आचार्यों का, विद्वानों का नाम हम लोग आपस में चर्चा किए, तो हमारे मित्र वर्य आचार्य डॉक्टर अविनेंद्र कुमार पांडे जी ने कहा, क्यों इतना अधिक विचार कर रहे हैं, आप बनमाली सर को बुलाइए और निवेदन करिए। जैसा आपने एक बार में ही हमारे अन्य सारी शंकाओं का समाधान करते हुए आपका नाम कहा और मैंने आपको फोन किया, आपने हमें सहर्ष अपना आशीर्वाद प्रदान किया। यह सौभाग्य बिरले को प्राप्त होता है। मैं धन्य हूँ इसके लिए और प्रणाम निवेदित करता हूँ आपको। आपकी बहुधा चर्चा हमारे उत्तर प्रदेश संस्कृत संस्थानम के आदरणीय प्रशासनिक अधिकारी महोदय, जो अभी जुड़े हुए भी हैं, वो जाने कि आपका व्याख्यान हो रहा है तो कहे मैं जरूर जुड़ता हूँ। और श्रीमान जगदानंद झा जी, जिनके नेतृत्व में हुए कार्यक्रम में आपका दर्शन भी मुझे लखनऊ में हुआ, और हमें हमेशा मार्गदर्शन करती हुई आदरणीय मंजूलता शर्मा जी भी आपका निरंतर चर्चा करती हैं आपके व्याख्यानों को लेकर के। हमारे बीच में हमारे अभिभावक
बिहार सरकार में विशेष सचिव रह चुके आदरणीय डॉक्टर उपेंद्र नाथ पांडे जी, गीता शुक्ला जी अभी जुड़ी हुई थी, डॉक्टर संध्या ठाकुर जी, डॉक्टर अर्चना श्रीवास्तवा जी, डॉक्टर प्रभात कुमार सिंह जी, वैष्णवी छवि जी, और पुनः एक विश्वास महोदय जुड़े हुए हैं। तो और लाइव इसका जो प्रसारण हो रहा है विश्व संस्कृत कुटुंबकम पर हो रहा है, वहाँ भी अन्य अन्य मित्रगण उपस्थित हैं, विद्वतगण उपस्थित हैं, जो उपस्थित होकर के इस व्याख्यान का आनंद ले रहे हैं। मैं चाहूंगा कि हम सभी अपने शोधार्थियों को, अपने मित्रों को इससे जोड़ें। जहां तक मुझे लगा, जैसा कि आज गुरु जी ने जो व्याख्यान दिया, यह एक शोध को व्यापक दृष्टि प्रदान करता है। जब बच्चे शोध करने के लिए आते हैं, उन्हें विषय क्या दिया जाए, मैं बैठे बैठे यही सोच रहा था। तो देखने को तो संस्कृत वाङ्मय में नारी विमर्श एक व्यापक भी है, लेकिन ऐसे लगा ठीक है, सामान्य बात है, ये कर देंगे। लेकिन इसमें इतने आयाम इसके आए आपके व्याख्यान में, जो हम आगे 9 दिनों में आपने यह दिग्दर्शन भी कराया कि इनका हम व्यापक विस्तार अगले 9 दिनों में पाएंगे यहाँ पर। और जो हमारे शोध छात्र या हम, तो हमारा ज्ञानवर्धन होगा, हमारे छात्रों और शोधार्थियों को एक नई दृष्टि प्राप्त होगी। तो मैं एक बार पुनः आप सभी को प्रणाम करते हुए औपचारिक धन्यवाद ज्ञापन हेतु मैं मित्रमणि डॉक्टर अवनींद्र कुमार पांडे जी से निवेदन करूंगा कि धन्यवाद ज्ञापन पूर्वक सत्र समापन की भी घोषणा करें। पांडे जी, धन्यवाद सर। स्वागत है। परम आदरणीय प्रोफेसर बनमाली बिस्वाल सर के श्री चरणों में सादर प्रणाम। सर को सुनने की अभिलाषा हमेशा हम लोगों के हृदय में जागृत रहती है, और कई बार सर की कविताएं भी हम लोगों को आमुख पटल के माध्यम से पढ़ने को मिलती हैं। उदात्त चिंतन उसमें, और भाषा का एक सरस और सरल प्रवाह सर की कविताओं में हम लोगों को देखने का अवसर प्राप्त होता है। आपका जो बीज वक्तव्य था, वस्तुतः बीज वक्तव्य के रूप में हम लोगों के सम्मुख उपस्थित हुआ। आदिकाल से लेकर के, अर्थात आदिम ग्रंथ ऋग्वेद से लेकर के अथर्ववेद, पुराण, ब्राह्मण ग्रंथ और आधुनिक समय तक जो चिंतन प्राप्त होता है नारी विमर्श का, बड़ा ही व्यापक आपने स्वरूप हम लोगों के सम्मुख उपस्थापित किया। इसमें एक एक विषय ऐसे आपने हमको संकेत के रूप में दिए, जिन विषयों को अब लेकर के आगे का व्याख्यान हम लोग संपादित कर सकते हैं। तो आपके इस अत्यंत गूढ़ और मौलिक व्याख्यान को सुनकर के हृदय अत्यंत प्रफुल्लित है। मैं पुनः सर आपको एक बार आपके श्री चरणों में प्रणाम करता हुआ आपको हार्दिक आभार ज्ञापित करता हूँ, और आपके मार्ग निर्देशन की अपेक्षा रखता हूँ कि जब भी आवश्यकता होगी सर का मार्ग निर्देशन हम लोगों को प्राप्त होता रहेगा। साथ ही में उपेंद्र पांडे सर जो उपस्थित हैं यहाँ, उनको भी मैं प्रणाम करता हूँ। मंजुलता शर्मा मैम, आपको भी, और अन्य अन्य जो भी मित्रगण हैं, आप सभी को मैं इस जगत जननी माँ अम्बा के इस पवित्र समय में आप सभी को सादर प्रणाम करता हुआ धन्यवाद ज्ञापित करता हूँ। धन्यवाद, नमस्कार। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः तु शान्तिर्भवतु। पुनः एक बार हम सर्वेभ्यः भारतीय नववर्षस्य हार्दिक्यः शुभाशयाः, प्रणामाः, नमो नमः। अमरवाणी विजयताम्। विजयताम, विजयताम।